कष्टतकले वे पूलयम रामरक्षास्तोत्रम् आपतामभहर्तारं दातारं सर्वसंवतां लोगाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारं भीदानां भीतिनाशनं द्विषतां कालदण्डं च रामचन्द्रं नमाम्यहम् नम कोदण्डहस्ताय सन्धिकृतशराय च खण्डिताखिलदैत्याय रामाय पन्निवारिणे अग्रदा पृष्ठतञ्झैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ च्छेदां रामलक्ष्मणौ श्रीरामरक्षास्तोत्रं सन्नद्धकवजी खड्गी चाबबाणधरो युवा गच्छन् ममाग्रतो स लक्ष्मणा रामाय रामभद्राय रामचन्द्राय वेधसे दघुनाथाय नाथाय सीधाया पदये नमः